वासुदेवाय। श्रीगुरुचरणकमलेभ्यो नमः। अथ 39:ओऽध्यायः। श्रीशुक उवाच। भगवान् पिता रात्रि शरदोत्फुल्लमल्लिका वीक्षरन्तुं मनश्चक्रे योगमायामुपाश्रितः। तदोड्डुराजः ककुभाकरैर्मुखं प्राच्या विलिम्पन्नरुणेन शन्तमे। सचर्षणीनामुदगाच्छुचो मृजन् प्रियप्रियाया इव दीर्घदर्शनः। दृष्ट्वा कुमुद्वन्तमखण्डमण्डलं रमाननाभं नवकुङ्कुमारुणं वनं च तत्कोमलगोभिरञ्जितं जगौकलं वामदृशां मनोहरम्। निशम्य गीतं तदनङ्गवर्धनं व्रजस्त्रियः कृष्णगृहीतमानसा। आजग्मुरन्योन्यमलक्षितोद्यमा स यत्र कान्तो जवलोलकुण्डला। दोहन्त्योऽभिययुः काश्चित् दोहं हित्वा समुत्सुका पयोधिश्रित्य संयाव मनुद्वास्या पराययुः। परिवेशयन्त्यस्तद्धित्वा पाययन्त्यः शिशून् पयः। शुश्रूषन्त्यः पतीन् काश्चित् दश्नन्त्योपास्य भोजनं। लिम्पन्त्यः प्रमृजन्त्योऽन्या अञ्जन्त्यः काश्चलोचने। व्यत्यस्तवस्त्राभरणा काश्चित् कृष्णान्तिकं ययुः। तावार्यमाणा पतिभिः पितृभिर्भ्रातृबन्धुभिः गोविन्दापहृतात्मानो नान्यवर्तन्त मोहितः। अन्तर्गृहगता काश्चित् गोप्यो लब्धविनिर्गमा कृष्णं तद्भावनायुक्ता दध्युर्मीलितलोचना। दुस्सह पृष्ठविरह तीव्रतापधुता शुभा ध्यानप्राप्ताच्युताश्लेष निर्वृत्या क्षीणमङ्गला। तमेव परमात्मानं जारबुद्ध्यापि सङ्गता जहुर्गुणमयं देहं सद्यः प्रक्षीणबन्धना। राजोवाच। कृष्णं विदुः परं कान्तं न तु ब्रह्मतया मुने। गुणप्रवाहो परमस्तासां गुणधियां कथम्। श्रीशुक उवाच। उक्तं पुरस्तादेतत्ते चैद्यः सिद्धिं यथा गतः। द्विषन्नपि ऋषिकेशं किमुताधोक्षजप्रिया। नृणां निःश्रेयसार्थाय व्यक्तिर्भगवतो नृप। अव्ययस्य प्रमेयस्य निर्गुणस्य गुणात्मनः। कामं क्रोधं भयं स्नेहः मैक्यं सौहृदमेव च नित्यं हरौ विदधतो यान्ति तन्मयतां हिते। न चैवं विस्मयकार्यो भवता भगवत्यजेत्। योगेश्वरेश्वरे कृष्णे यत एतद्विमुच्यते। तादृष्ट्वान्तिकमायाता भगवान् व्रजयोषितः। अवदद्वदतां श्रेष्ठो वाचः पेशैर्विमोहयन्। श्रीभगवानुवाच। स्वागतं वो महाभागा प्रियं किं करवाणि वः। व्रजस्यानामयं कश्चित् ब्रूतागमनकारणम्। रजन्येषा घोररूपा घोरसत्त्वनिषेविता। प्रतीयात व्रजं नेह स्थेयं स्त्रीभिः सुमध्यमा। मातरः पितरः पुत्रा भ्रातरः पतयश्च वः। विचिन्वन्ति ह्यपश्यन्तो
मा क्रीड्वं बन्धुसाध्वसम् दृष्टं वनं कुसुमितं राकेशकररञ्जितं यमुनानिलनीलैजा तरुपल्लवशोभितं तद्यातमाचिरं गोष्ठं शुश्रूषध्वं पतिं सति क्रन्दन्ति वत्सा बालाश्च तान् पाययत दुह्यत अथवा मदभिस्नेहाद् भवत्यो यन्त्रिताशया आगताह्युपपन्नं वा प्रीयन्ते मयि जन्तवः भर्तुः शुश्रूषणं स्त्रीणां परो धर्मो ह्यमायया तद्बन्धूनां च कल्याण्या प्रजानां चानुपोषणं दुःशीलो दुर्भगो वृद्धो जडो रोग्यधनोऽपि वा पतिः स्त्रीभिर्न हातव्यो लोकेप्सुभिरपातकी अस्वर्ग्यमयशस्यं च फल्गुकृच्छ्रं भयावहं जुगुप्सितं च सर्वत्र औपपत्यं कुलस्त्रिया श्रवणाद् दर्शनाध्यानान् मयि भावोऽनुकीर्तनात् न तथा सन्निकर्षेण प्रतियात ततो गृहान्। श्रीशुक उवाच इति विप्रियमाकर्ण्य गोप्यो गोविन्दभाषितं विषण्णा भग्नसङ्कल्पाश्चिन्ता मा पुर्दुरत्यया कृत्वा मुखान्यवशुचः श्वसनेन शुष्यद् बिम्बाधराणि चरणेन भुवं लिखन्त्यः आस्त्रैरुपात्तमशिभिः कुचकुङ्कुमानि तास्तुर्मृजन्त्य उरुदुःखभरास्मतूष्णीम् प्रेष्ठं प्रियेतरमिव प्रतिभाषमाणं कृष्णं तदर्थविनिवर्तित सर्वकामा नेत्रे विमृज्य रुदितोपहते स्म किञ्चित् संरम्भ गद्गदगिरो ब्रुवतानुरक्ता गोप्यः ऊचुः मैवं विभोर्हति भवान् गदितुं नृशंसं सन्त्यज्य सर्वविषयास्तव पादमूलम् भक्ता भजस्व दुर्वग्रहमात्यजास्मान् देवो यथादिपुरुषो भजते मुमुक्षु यत्पत्यपत्यसुहृदामनुवृत्तिरङ्गा स्त्रीणां स्वधर्म इति धर्मविदा त्वयुक्तम् अस्त्वेवमेतदुपदेशपदे त्वयीशे प्रेष्ठो भवास्तनुभृतां किल बन्धुरात्मा कुर्वन्ति हि त्वयिरतिं कुशला स्वात्मन् नित्यप्रिये पतिसुतादिभिरार्तिदैः किम् तन्नः प्रसीद परमेश्वरमास्मच्छिन्द्या आशाम्भृतां त्वयि चिरादरविन्दनेत्र चित्तं सुखेन भवतापहृतं गृहेषु यन्निर्विशत्युतकरावपि गृह्यकृत्यै पादौ पदं अचलतस्तव पादमूलात् याम कथं व्रजमथो करवाम किं वा सिञ्चाङ्गनस्त्वदधरामृतपूरकेण हासावलोककलगेतजहृच्छयाग्निं नो चेद्वयं विरहजाग्न्युपयुक्तदेहा ध्यानेन याम पदयो पदवीं सखेते यर्ह्यम्बुजाक्ष तव पादतलं रमाया दत्तक्षणं क्वचिदरण्यजनप्रियस्य अस्प्राक्ष्म तत्प्रभृति नान्यसमक्षमङ्ग स्थातुं त्वयाभिरमिता बत पारयाम श्रीर्यत्पदाम्बुजरजश्चकमे तुलस्या लब्ध्वापि वक्षसि पदं किल भृत्यजुष्टम् यस्या स्ववीक्षणकृतेऽन्यसुरप्रयासस्तद्वद् वयं च तव पादरज प्रपन्ना
तन्नः प्रसीद वृजिनार्दनतिङ्घ्रिमूलं प्राप्ता विसृज्य वसति त्वदुपासनाशा त्वत्सुन्दरस्मितनिरीक्षण तीव्रकाम तप्तात्मनां पुरुषभूषण देहि दास्यम् वीक्ष्यालकावृतमुखं तव कुण्डलश्री गण्डस्थलाधरसुधं हसितावलोकम् दत्ताभयं च भुजदण्डयुगं विलोक्य वक्षश्रिये करमणं च भवामदास्यः कास्त्र्यङ्गते कल्पदायतमूर्छितेन सम्मोहितार्यचरितान्न चले स्त्रिलोक्याम् त्रैलोक्यसौभगमिदं च निरीक्ष्य रूपं यद्गोद्विजद्रुममृगापुलकान्यबिभ्रन् व्यक्तं भवान् व्रजभयार्तिहरोऽभिजातो देवो यथातिपुरुषः सुरलोकगोप्ता तन्नो निधेः करपङ्कजमार्तबन्धो तप्तस्तनेषु च शिरस्सु च किङ्करीणाम् श्रीशुकोवाच इति विक्लवितं तासां श्रुत्वा योगेश्वरेश्वरः प्रहस्य सदयं गोपीरात्मा रामोऽप्यरीरम ताभिः समेताभिरुदारचेष्टिता प्रियेक्षणोत्फुल्लमुखीभिरच्युतः उदारहासद्विजकुन्ददीधितिर्व्यरोचतैणाङ्क इवोडुभिर्वृतः उपगीयमानोद्गायन् वनिता शतयूथपः मालां बिभ्रद्वैजयन्तीं व्यचरन् मण्डयन् वनं नद्या पुलिनमाविश्य गोपीभिर्हिमवालुकम् रेमे तत्तरलानन्द कुमुदा मोदवायुना बाहुप्रसारपरिरम्भकरालकोरो निवेस्तन्नाल्लभन नर्मनखाग्रपाते शैल्यावलोकहसितैर्व्रजसुन्दरीणा मुत्तम्भयन् रतिपतिं रमयञ्चकार एवं भगवतः कृष्णाल्लब्धमाना महात्मनः आत्मानं मेनिरे स्त्रीणां मानिन्योऽभ्यधिकं भुवि तासां तत्सौभगमदं वीक्ष्यमानं च केशव प्रशमाय प्रसादाय तत्रैवान्तरधीयत। ॐ नमो भगवते वासुदेवाय। ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे भगवतो रासक्रीडावर्णनं नाम एकोनत्रिंशोपारायणः। भगवते श्रीमन्नारायणार्पणमस्तु। ॐ नमो भगवते वासुदेवाय। श्रीगुरुचरणकमलेभ्यो नमः। अथ 30ोऽध्यायः। श्रीशुक उवाच अन्तर्हिते भगवति सहसैव व्रजाङ्गनः अतप्यस्तमचक्षाणः करेण्य इव यूथपम् गत्यानुरागस्मितबिभ्रमेक्षितैर्मनोरमालापविहारविभ्रमे आक्षिप्तचित्तः प्रमदारमापते स्तास्ता विचेष्टा जगृहुस्तदात्मिकः गतिस्मितप्रेक्षणभाषणादिषु प्रिया प्रियस्य प्रतिरूढमूर्तयः असावहं त्वेत्यपलास्तदात्मिका न्यवेतिषु कृष्णविहारविभ्रमा गायन्त्य उच्चैरमुमेव संहता विचिक्युरुन्मत्तकवद्वनाद्वनम् पप्रच्छुराकाशवदन्तरं बहिर्भूतलसन्निभाननाः
भूतेषु सन्तं पुरुषं वनस्पति दृष्टो वा कच्चिदश्वत्थ प्लक्षन्यग्रोधनो मनः नन्दसूनुर्गतो हृत्वा प्रेमहासावलोकनै कच्चित् कुरवकाशोक नागपुन्नागचम्पकः रामानुजो मानिनीना मितो दर्पहरस्मितः कच्चित् तुलसी कल्याणी गोविन्दचरणप्रिये सह त्वालिकुलैर्बिभ्रद् दृष्टस्तेति प्रियोच्युतः मालत्यदर्शिवः कच्चिन् मल्लिके जातियूथिके प्रीतिं वो जनयन् यात करस्पर्शेन माधवः चोतप्रियालपनशासनकोविदार जम्बवर्कबिल्वबकुलाम्रकदम्बनीपा ये परार्थभवकायमुनोपकूला संसन्तु कृष्णपदवीं रहितात्मनाम्नः किं ते कृतं क्षितितपोपत केशवाङ्घ्रे स्पर्शोत्सवोत्पुलकिताङ्गरुहैर्विभासि अप्यङ्घ्रिसम्भव उरुक्रमविक्रमाद्वा आहो वराह वपुषः परिरम्भणेन अप्येण पत्न्युपगतः प्रिय एव गात्रैस्तन्वन्दृशां सखिषु निर्वृतिमच्युतो वः कान्ताङ्गसङ्गकुचकुङ्कुमरञ्जिताया कुन्दस्रजः कुलपतेरिहवाति गन्धः बाहुं प्रियांस उपधाय गृहीतपद्मो रामानुजस्तुलसीकालिकुलैर्मदान्धैः अन्वीयमान इहवस्तरवः प्रणामम् किं वाभिनन्दति चरन् प्रणयावलोकैः पृच्छते माल्लता बाहु नप्याश्लिष्टा वनस्पतिः नूनं तत्करजस्पृष्टा बिभ्रत्युत्पुलकान्यहो इत्युन्मत्तवचो गोप्यः कृष्णान्वेषणकातरा लीला भगवतस्तास्ता ह्यनुचक्रुस्तदात्मिकः कस्याश्चित् पूतनायन्त्या कृष्णायन्त्यपि वत्स्तनं तोकायित्वा रुदत्यन्या पदाहञ्छकटायतीम् दैत्यायित्वा जहारान्या मेका कृष्णार्भभावनां हृङ्गयामास काप्यङ्घ्रि कर्षन्ति घोषनिःस्वनैः कृष्णरामायिते द्वे तु गोपायन्त्यश्च काश्चन वत्सायतीं हन्ति चान्या तत्रैका तु बकायतीम् आहूय दूरगायद्वत् कृष्णस्तमनुकुर्वतीं वेणुं क्वणन्तीं क्रीडन्ति मन्या शंसन्ति साध्विति कस्याचित् स्वभुजं न्यस्य चलन्त्याः पराननु कृष्णोऽहं पश्यत गतिं ललितामिति तन्मना माभीष्टवातवर्षाभ्यां तत्राणं विहितं मया इत्युक्त्वैकेन हस्तेन यतन्त्युन्निदधेम्बरम् आरुह्येका पदाक्रम्य शिरस्याः परां नृप दुष्टा हे गच्छ जातोऽहं खलानां ननु दण्डधे तत्रैकोवाच हे गोपा दावाग्निं पश्यतोल्बणम् चक्षुष्याश्वपि दध्वं वो द्विधासे क्षेममञ्जसा बद्धान्यया स्रजा काचित्
तन्वे तत्र उलूखले भीता सुदृक्पिधायास्यं भेजे भीतिविडम्बनम् एवं कृष्णं पृच्छमाना वृन्दावनलतास्तरून् व्यचक्षतवनोद्देशे पदानि परमात्मनः पदानि व्यक्तमेतानि नन्दसूनोर्महात्मनः लक्ष्यन्ते हि ध्वजाम्भोज वज्राङ्कुशयवादिभिः तैस्तै पदैस्तत्पदवी मन्विच्छन्त्युग्रतो बलः बद्ध्वा पदैः सुप्रीक्तानि विलोक्यार्ता समब्रुवन् कस्यापदानि चैतानि यातायानन्दसूनुना आसन्न्यस्तप्रकोष्ठाय करेणो करिणा यथा अनयाराधितो नूनं भगवान् हरिरीश्वरः यन्नो विहाय गोविन्द प्रीतो यामनयद्रः धन्या अहो अमि आल्यो गोविन्द्राङ्घ्र्यब्जरेण वा यान् ब्रह्मेशो रमादेवी दधुर्मूर्ध्न्यघनुत्तये तस्या अमुनि न क्षोभं कुर्वन्त्युच्चैः पदानि यत् यैकापहृत्य गोपीनां रहो भुङ्क्तेच्युताधरम् न लक्ष्यन्ते पदान्यत्र तस्या नूनं तृणाङ्कुरे खिद्यत् सुजाताङ्घ्रितला मुन्निन्ये प्रेयसीं प्रियः इमान्यधिकमग्नानि पदानि वहतो वधूं गोप्यः पश्यत कृष्णस्य भाराक्रान्तस्य कामिनः अत्रावरोपिता कान्ता पुष्पहेतोर्महात्मना अत्र प्रसूना वचयः प्रियार्थे प्रेयसा कृतः प्रपदाक्रमणे एते पश्यता सकले पदे केशप्रसाधनं त्वत्र कामिन्या कामिना कृतम् तानि चूडयता कान्ता मुपविष्टमिह ध्रुवम् रेमे तया चात्मरत आत्मा रामोऽप्यखण्डितः कामिनां दर्शयन् दैन्यं स्त्रीणां चैव दुरात्मताम् इत्येवं दर्शयन्त्यस्ताश्चेरुर्गोप्यो विचेतसः यां गोपीं मनयत्कृष्णो विहायान्याः स्त्रियो वने सा च मेने तदात्मानं वरिष्ठं सर्वयोषितां हेत्वा गोपी कामयाना मामसौ भजते प्रियः ततो गत्वा वनोद्देशं दृप्ता केशवमब्रवीत् न पारयेऽहं चलितो नय मां यत्र ते मनः एवमुक्ता प्रिया माह स्कन्ध आरुह्यतामिति ततश्चान्तर्दधे कृष्ण सा वधूरन्वतप्यत हा नाथ रमण प्रेष्ठ क्वासि क्वासि महाभुज दास्यास्ते कृपणाया मे सखे दर्शय सन्निधिम् अन्विच्छन्त्यो भगवतो मार्गं गोप्यो विदूरतः ददृशुः प्रियविश्लेष मोहितां दुःखितां सखीम् तया कथितमाकर्ण्य मानप्राप्तिं च माधवात् अवमानं च दौरात्म्यात् विस्मयं परमं ययुः ततो विशन् वनं चन्द्र ज्योत्स्ना यावद्विभाव्यते तमः प्रविष्टमालक्ष्य ततो निववृतुः स्त्रियः तन्मनस्कास्तदालापास्तत्र
तद्विचेष्टास्तदात्मिकः तद्गुणान्येव गायन्त्यो नात्मा गाराणि सस्मरुः पुनः पुलिनमागत्य कालिन्द्या कृष्णभावनः समवेताज्जगुः कृष्णं तदा गमनकाङ्क्षितः। ओम नमो भगवते वासुदेवाय। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां त्रिंशोपारायणो भगवते श्रीकृष्णार्पणमस्तु। ओम नमो भगवते वासुदेवाय। श्रीगुरुचरणकमलेभ्यो नमः। अथ 31 गोप्यः ऊचुः जयति तेऽधिकं जन्मना व्रजः श्रयत इन्दिरा शश्वदत्रहे दयित्रदृश्यतां दिक्षुतावकास्त्वयि धृतासवस्त्वां विचिन्वते शरदुदाशये साधुजातसत् सरसिजोदर श्रीमुषादृशा सुरतनाथ ते शुल्कदासिका वरद निघ्नतो नेह किं वध विषजलाप्ययात् व्यालराक्षसात् वर्षमारुताद्वैद्युतानलात् विषमयात्मजात् विश्वतो भयात् दृषभते वयं रक्षितामुः न खलु गोपिका नन्दनो भवात् नखिलदेहिनामन्तरात्मद्रे विखन्नसार्थितो विश्वगुप्तये सख उदीयमान् सात्वतां कुले विरचिताभयं वृष्णिधुर्यते चरणमीयुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि देहिना श्रीकरग्रहम् व्रजजनार्तिहन् वीरयोषितां निजजनस्मय ध्वंसनस्मित भज सखे भवत् किङ्करीस्मनो जलरुहननं चारुदर्शय प्रणतदेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुचेषु नः कृन्धिरिच्छयम् मधुरया गिरा वल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षणा विधिकरीरिमा वीरमुह्यते रधरसीधुना प्याययस्वना तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जना प्रहसितं प्रिय प्रेमवीक्षणं विहरणं च ते ध्यानमङ्गलम् रहसि संविदो या हृदि स्पृशः कोहकनो मनः क्षोभयन्ति चलसि यद्व्रजाच्चारयन् पशून् नलिनसुन्दरं नाथ ते पदं शीलतृणाङ्कुरैः सीदतीति न
कलिलतां मनः कान्त गच्छति दिनपरीक्षये नीलकुन्तले वनरुहाननं बिभ्रदावृतं घनरजस्वलं दर्शयन् मुहुर्मनसि न स्मरं वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं शन्तमं च ते रमणनस्तनेश्वरपयाधिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागवे स्मारणं नृणां वितरवीरनस्ते धरामृतम् अटति यद्भवानन्निकाननं त्रुटिर्युगायते त्वामपश्यताम् कुटिलकुन्तलं श्रीमुखं च ते जड उदीक्षतां पक्ष्मकृदृशाम् पतिसुतान्वय भ्रातृबान्धवा नतिविलङ्घ्यतेऽन्त्यच्युतागता गतिविदस्तवोद्गीतमोहिता केतवयोषितः कस्त्यजिन्निषे रहसि संविदं हृच्छयोदयं प्रहसिताननं प्रेमवीक्षणम् बृहदुरश्रियो वीक्ष्य धाम ते मुहुरति स्पृहा मुह्यते मनः व्रजवनौकसां व्यक्तिरङ्गते वृजनिहन्त्यलं विश्वमङ्गलम् त्यजमनार्चनस्त्वत्स्पृहात्मनां स्वजनहृद्रुजां यन्निषूदनम् यत्ते सुजातचरणाम्बुरुहं स्तनेषु भीताशनै प्रियदधीमहि कर्कशेषु तेनाटवे मटसि तद्व्यथतेन किंस्वित् ऊर्पादिभिर्भ्रमति धीर्भवदायुषां नः। ओम नमो भगवते वासुदेवाय। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे रासक्रीडायां गोपीगीत नाम 31 पारायणः। श्रीकृष्णार्पणमस्तु। ओम नमो भगवते वासुदेवाय। श्रीगुरुचरणकमलेभ्यो नमः। अथ 32 पारायणः। श्रीशुक उवाच इति गोप्यः प्रगायन्त्य प्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शनलालसा तासामाविरभूच्छौरे स्मयमानमुखाम्बुजः पीताम्बरधरः स्रग्वी साक्षान्मन्मथमन्मथः तं विलोक्यागतं प्रेष्ठं प्रीत्युत्फुल्लदृशो बलः उत्तस्थुर्युगपत्सर्वास्तन्वः प्राणमिवागतम् काचित्कराम्बुजं शौरेर्जगृहेऽञ्जलिना मुदा काचिद्दधार तद्बाहु मनसे चन्दनरोषितम् काचिदञ्जलिना गृह्णात् तन्वी ताम्बूलचर्वितम् एका तदङ्घ्रिकमलं सन्तप्तास्तनयोरधा एका भ्रुकुटिमाबध्य प्रेमसंरम्भविह्वला घ्नति वैक्षत्कटाक्षेपैः सन्दष्टदशनच्छदा
अपरान्निमिषदृग्भ्यां जुषाण तन्मुखाम्बुजम् आपेतमपि नातृप्यत् सन्तस्तच्चरणं यथा तं काचिन्नेत्ररन्ध्रेण हृदि कृत्य निमील्य च पुलकाङ्घ्र्युपगुह्यास्ते योगेवानन्दसम्प्लुता सर्वास्ता केशवालोक परमोत्सवनिर्वृतः जहुर्विरहजं तापं प्राज्ञं प्राप्य यथा जनः ताभिर्विधूतशोकाभिर्भगवानच्युतो वृतः व्यरोचताधिकं तात पुरुषः शक्तिभिर्यथा ता समादाय कालिन्द्या निर्वेश्य पुलिनं विभुः विकसत् कुन्दमन्दार सुरभ्य नीलषट्पदम् शरच्चन्द्रांशुसन्दोह ध्वस्तदोषात्तमः शिवम् कृष्णाया हस्ततरला चितकोमलवालुकम् तद्दर्शनाह्लादविधूतहृद्रुजो मनोरथान्तं श्रुतयो यथा ययुः स्वैरुत्तरीये कुचकुङ्कुमाङ्कितये रचे कृपन्नासनमात्मबन्धवे तत्रोपविष्टो भगवान् स ईश्वरो योगेश्वरान्तर्हृदि कल्पितासनः चकास गोपे परिषद्गतोर्चितस्त्रैलोक्यलक्ष्मीकपदं वपुर्दध सभाजयित्वा तमनङ्गदीपनं सहासलीलेक्षणबिभ्रमभ्रुवा संस्पर्शनेनाङ्ककृताङ्घ्रिहस्तयो संस्तुत्य ईषत् कुपिता बभाषिरे गोप्यः ऊचुः भजतोऽनुभजन्तेक एक एतद्विपर्ययम् नोभयाश्च भजन्त्येक एतन्नो ब्रूहि साधुभो श्रीभगवानुवाच मिथो भजन्ति ये सख्यः स्वार्थे कान्तोद्यमाहिते न तत्र सौहृदं धर्म स्वार्थार्थं तद्धि नान्यथा भजन्त्य भजतो ये वै करुणापितरो यथा धर्मो निरपवादोऽत्र सौहृदं च सुमध्यमः भजतोऽपि न वै केचित् भजन्त्य भजतः कुतः आत्मा रामा ह्याप्तकामा अकृतज्ञा गुरुद्रुह नाहं तु सख्यो भजतोऽपि जन्तून् भजाम्यमीषामनुवृत्तिवृत्तये यथा धनोल्लब्धधने विनष्टे तच्चिन्तयान्यन्निभृतो न वेद एवं मदर्थोज्झितलोकवेद स्वानां हि वो मय्यनुवृत्तये बला मया परोक्षं भजतातिरोहितं मा सूयितुमर्हथ तत्प्रियं प्रिया न पारयेऽहं निरवद्य संयुजां स्वसाधुकृत्यं विबुधायुषापि वा या मा भजन् दुर्जरगेह शृङ्खला संवृश्य तद्वः प्रतियातु साधुना। ओम नमो भगवते वासुदेवाय। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे द्वात्रिंशोपारायणो भगवते श्रीकृष्णार्पणमस्तु। ओम नमो भगवते वासुदेवाय।
श्रीगुरुचरणकमलेभ्यो नमः। अथ त्रयस्त्रिंशोऽध्यायः। श्रीशुक उवाच। इत्थं भगवतो गोप्यः श्रुत्वा वाचः सुपेशलः जहुर्विरहजं तापं तदङ्गोपचिताशिषः। तत्रारभत गोविन्दो रासक्रीडामनुव्रते स्त्रीरत्नैरन्वितः प्रेतैरन्योन्याबद्धबाहुभिः। रासोत्सवः सम्प्रवृत्तो गोपीमण्डलमण्डितः योगेश्वरेण कृष्णेन तासां मध्ये द्वयोर्द्वयोः प्रविष्टेन गृहीतानां कण्ठे स्वनिकटं स्त्रियः। इयं मन्येरन्नभस्तावद्विमानशतसङ्कुलं दिवौकसां सदाराणामौत्सुक्यापहृतात्मनां। ततो दुन्दुभयोर्नेदुर्निपेतुः पुष्पवृष्टयः जगुर्गन्धर्वपतयः सस्त्रीकास्तद्यशोमलं। वलयानां नूपुराणां किङ्किणीनां च योषितां सप्रियाणामभूच्छब्दस्तुमुलो रासमण्डले। तत्राति शुशुभे ताभिर्भगवान् देवकीसुतः मध्ये मणीनां हैमानां महामरकतो यथा। पादन्यासैर्भुजविधुतिभिः संस्मृतैर्भ्रूविलासैर्भज्यन् मध्येश्चलकुचपटे कुण्डलैर्गण्डलूलैः। स्विद्यन्मुख्यः कबररशनाग्रन्थयः कृष्णबध्वो गायन्तस्तं तडित इव तामेघचक्रे विरेजुः। उच्चैर्जगुर्नित्यमाना रक्तकण्ठ्यो रतिप्रियः कृष्णाभिमर्शमुदिता यद्गीतेनेदमावृतम्। काचित् समं मुकुन्देन स्वरजातिरमिश्रिता उन्निन्ये पूजिता तेन प्रीयता साधु साध्विति। तदेव ध्रुवमुन्निन्ये तस्यै मानं च बह्वदात्। काचित् रासपरिश्रान्ता पार्श्वस्थस्य गदाभृतः जग्राह बाहुना स्कन्धं श्लथद्वलयमल्लिका। तत्रैकांसगतं बाहुं कृष्णस्योत्पलसौरभं चन्दनालिप्तमाभ्याय हृष्टरोमाच्युचुम्बः। कस्याश्चिन्नाट्यविक्षिप्तकुण्डलद्विषमण्डितं गण्डं गण्डे सन्दधत्या आदात्ताम्बूलचर्वितम्। नृत्यन्ती गायति काचित् कूजन्नूपुरमेखला पार्श्वस्थाच्युतहस्ताब्जं श्रान्ताधात्स्तनयो शिवम्। गोप्यो लब्ध्वाच्युतं कान्तं श्रिय एकान्तवल्लभम् गृहीतकण्ठ्यस्तद्दोर्भ्यां गायन्त्यस्तं विजर्हिरे। कर्णोत्पलालकविटङ्ककपोलघर्म वक्त्रश्रियो वलयनूपुरघोषवाद्यै। गोप्यः समं भगवता नृतुस्वकेश स्रस्तस्रजो भ्रमरगायकरासगोष्ठ्याम्। एवं परिष्वङ्गकराभिमर्श स्निग्धे क्षणोद्दामविलासहासै। रेमे रमेशो ब्रजसुन्दरीभिर्यथार्भकः स्वप्रतिबिम्बविभ्रमः। तदङ्गसङ्गप्रमुदाकुलेन्द्रिया केशान्दुकूलं कुचपट्टिकां वा नाञ्जः प्रतिव्योढुमलं व्रजस्त्रियो विस्रस्तमालाभरणा कुरुद्वः।
कृष्णविक्रीडितं वीक्ष्य मुमुहुखेचरस्त्रियः कामार्दितः शशाङ्कश्च सगणो विस्मितोऽभवत् कृत्वा तावन्तमात्मानं यावतीर्गोपयोषितः रेमे स भगवांस्ताभिरात्मा रामोऽपि लीलया तासां मतिविहारेण श्रान्तानां वदनानि सह प्रामृजत्करुणः प्रेम्णा श्रन्तमेनाङ्गपाणिना गोभ्यः स्फुरत्पुरटकुण्डलकुन्तलत्विड् गण्डश्रिया सुधितहासनिरीक्षणेन मानं दधत्यऋषभस्य जगुकृतानि पुण्यानि तत्कररुहस्पर्शप्रमोदा ताभिर्युतः श्रममपोहितुमङ्गसङ्ग घृष्टस्रजः सकुचकुङ्कुमरञ्जिताया गन्धर्वपालिभिरनुद्रुत आविशद्वा श्रान्तो गजेभिर्भराडिव भिन्नसेतुः सोम्भस्यलं युवतिभिः परिषिच्यमानः प्रेम्णेक्षितः प्रहसतिभिरितस्ततुङ्ग वैमानिकैकुसुमवर्षिभिरीड्यमानो रेमे स्वयं स्वरतिरत्र गजेन्द्रलीलः ततश्च कृष्णो पवने जलस्थल प्रसूनगन्धानिलजुष्टदिक्कटे चचार भृङ्गप्रमदागणावृतो यथा मदच्युद्विरदः करेणुभिः एवं शशाङ्कांशु विराजिता निशा स सत्यकामोऽनुरता बलागणः शिशेव आत्मन्यवरुद्धसौरतः सर्वः शरत्काव्यकथारसाश्रया राजोवाच संस्थापनाय धर्मस्य प्रशमायेतरस्य च अवतीर्णो हि भगवानंशेन जगदीश्वरः स कथं धर्मसेतूनां वक्ता कर्ताभिरक्षिता प्रतीपमाचरद् ब्रह्मन् परदाराभिमर्शनम् आप्तकामो यदुपतिः कृतवान् वै जुगुप्सितम् किमभिप्राय एतं न संशयं छिन्धि सुव्रत श्रीशुक उवाच धर्मव्यतिक्रमो दृष्टः ईश्वराणां च साहसम् तेजेयसां न दोषाय वह्ने सर्वभुजो यथा नैतत् समाचरेज्जातु मनसापि ह्यनीश्वरः विनश्यत्याचरन्मोढ्या यथा रुद्रोब्धिजं विषम् ईश्वराणां वचः सत्यं तथैवाचरितं क्वचित् तेषां यत् स्ववचो योक्तं बुद्धिमांस्तत्समाचरेत् कुशलाचरितेनैषा मिह स्वार्थो न विद्यते विपर्ययेण वा नर्थो निरहङ्कारिणां प्रभो किमुताखिलसत्त्वानां तिर्यं मर्त्यतिवौकसाम् ईशितुश्चेशितव्यानां कुशलान्वयः यत्पादपङ्कजपरागनिषेव तृप्ता योगप्रभावविधुताखिलकर्मबन्धा स्वैरं चरन्ति मुनयोऽपि न नह्यमानास्तस्येच्छया तव पुषः कुत एव बन्धः गोपीनां तत्पतीनां च सर्वेषामेव देहिनां योऽन्तश्चरति सोऽध्यक्ष
क्रीडनेह देहभाक् अनुग्रहाय भूतानां मानुषं देहमास्थितः भजते तादृशी क्रीडा या श्रुत्वा तत्परो भवेत् नासूयन् खलु कृष्णाय मोहितास्तस्य मायया मन्यमानः स्वपार्श्वस्थान् स्वान् स्वान् दारान् प्रजौकसः ब्रह्मरात्रौपावृत्ते वासुदेवानुमोदितः अनिच्छन्त्यो ययुर्गोप्य स्वगृहान् भगवत्प्रिया विक्रीडितं व्रजवधूभिरिदं च विष्णो श्रद्धान्वितो न शृणुयादथ वर्णयेद्यः भक्तिं परां भगवते प्रतिलभ्य कामं हृद्रोगमाश्वपहिनोत्यचिरेण धीरा। ओम नमो भगवते वासुदेवाय। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडावर्णनं नाम त्रयस्त्रिंशोपारायणः। श्रीकृष्णार्पणमस्तु।